నమస్కారం నా పేరు సురేఖా అండి ఇప్పుడు చంద్రశేఖరాష్ట్రకం చెప్తాను శివాయ నమః చంద్రశేఖర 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 పాహిమా చంద్రశేఖర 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 రక్ష రత్నసానుసరాసనం रजताद्रिशृङ्गनिकेतनं सिञ्जनीकृतपन्नगेश्वरमच्युताननसायकं क्षिप्रधक्तपुरत्रयं त्रिदिवालैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै पञ्चपादपपुष्पगन्धपदाम्बुजद्वयशोभितं बाललोचनजातपादकदग्धमन्मदविग्रहं भस्मदिग्धकलेभरं भवनासनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति मत्तवारणमुख्यचर्मकृतोत्तरीय मनोहरं देवसिन्धुतरङ्गश्रीकर देवसिन्धुतरङ्गश्रीकरसिक्थसुब्रजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यक्षराजसकं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतं चारुवामकलेबरं परं क्ष्वेडनीलगळं परस्वदधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै कुण्डलीकृतकुण्डलेश्वर कुण्डलं वृषवाहनं नारदादिमुनीश्वर स्तुतवैभवं भुवनेश्वरम् मरपादपं समानान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः जम्भवरोगिण मखिलापदमपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्गनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परमप्रमेयमनुत्तमं सोमवारिदभूहुतासन सोमपानिखिलाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति विश्वसृष्टिविदायिनं पुनरेव पानलतःपरं संहरन्तमपि प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निसं गणनाथयूदसमन्वितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै मृत्युभीतमृकण्डुसूतकृतस्तव शिवसन्निधौ यत्र कुत्र च यः पटेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगमात्मकिलार्धसम्पदमादरात् पूर्णमायुररोगतामखिलार्धसम्पदमाधरा चन्द्रशेखर एव तत्स ददाति मोक्तिमयत्नता इति श्रीचन्द्रशेखराष्टकस्तोत्रं सम्पूर्णम्